श्रीगुरुभ्यो नमः ॐ तत्सत् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कविनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पथ आनः शृणन् नोति विसीदसादनं श्रीमहागणपतये नमः एकदन्तं महाकायं लम्बोदरं गजाननं विघ्नविनाशकं देवंहिरम्बं प्रणमम्यहम् ओ गुरुदेवाय विद्महे श्रीचैतन्यरूपाय धीमहि तन्नो गुरु प्रचोदयात् ओ गुरुर्ब्रह्मा गुरु रेवा, परं ब्रह्म तस्मै श्रीगुरवे नमः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरिनारायणि नमोस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तु ते शरनागतदीनार्तपरित्राणपरायणे सर्वैर्ती हरे देवी नारायणी नमस्तु जयंती मंगलाकाल भद्रकाी दुर्गा दुर्गाशीवा क्षमात् वाहामस्तु ते महीने महामाये चामुंडे मुंडमि आयुरारोग्य देहि देवी नमस्त काली काली महाकाली काली के पापहारिणे धर्मकाम दी नारायणी ओ शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महाराभे नारायणी नमोस्तुते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणी नमोस्तु ते ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ नमः शिवाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्धनान् मृत्युर्मोक्षीयमामृतात् महाकालं यजे देव्या दक्षिणे धूम्रवर्णकं बिभ्रतं दण्डखट्ट तंगो दंश्त्रभीमा मुखं शिष्यं व्याग्रचर्मावृता कटिंग तुंदिलंग रक्तवासं सं त्रिनेत्रा मूर्धकेशंच मुंड माला विभूषितं जटाभारलसचंद्राखण्डा तत्पुरुषाय विधमहे महादेवाय धीमहि तन्नो तोद्र प्रचोदया अथ श्रीमहारवस्त्र ओ महाकाल महाकाय महाकाल जगत्पते महाकाल महाकाल नमुस्तु ते महाकालमहादेव महाकालमहाप्रभो महाकालमहारुद्रमहाकाल नमुस्तु ते महाकालमहाज्ञानमहाकालतमोपहन् महाकालमहाकालमहाकालनमस्तु महा महा ते भवाय च नमस्तुभ्यं शर्वाय च नमो नमः रुद्राय च नमस्तुभ्यं पशूनां पतये नमः क्राय च नमस्तुभ्यं महादेवाय वै नमः भीमाय च नमस्तुभ्यं ईशन्नाय नमो नमः ईश्वराय नमस्तुभ्यं तत्पुरुषाय वै नमः सद्यजात नमस्तुभ्यं शुक्लवर्ण नमो नमः अधः कालाग्निरुत्राय रुद्ररूपाय वै नमः स्थित्युत्पत्तिलयानां च हेतुरूपाय वै नमः परमेश्वररूपस्त्वं नील एवं नमोस्तु ते पवनाय नमस्तुभ्यं हुतश नमस्तु ते सोमरूपा नमस्तुभ्यं सूर्यरूप नमोऽस्तु ते यजमान नमस्तुभ्यं आकर्षाय नमो नमः सर्वरूप नमस्तुभ्यं विश्वरूप नमोस्तु ते ब्रह्मरूप नमस्तुभ्यं विष्णुरूप नमोस्तु ते रुद्ररूप नमस्तु महाकाल नमस्तुते स्थावराय नमस्तुभ्यं जंगमाय नमो नमः नमः नमाह स्थावर जंगम शाश्वताय नमो हुं हुंकार नमस्तुभ्यं निष्कलाय नमो नमः अनाद्यन्तमहाकालनिर्गुणाय नमो नमः प्रसीद मे नमो नित्यं मेघवर्ण ते प्रसीद मे महेशन दिग्वशा नमो नम ओं स्वाहा संपूर्ण सच्चिदानंदतेजस सो अहं सोहंहसा ते नम फलश्रुति

পাঁচ ছাত